महतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो श्रीमानमेयात्मा महादिदृग महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः सन्दाता सन्निवान् स्थिरः अजोदुर्दर्शनः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदारधीः अग्रणिर्ब्राह्मणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्धनः संवर्तको मन्येरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृङ् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टपृच्छुचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णु